श्रीमद्वाल्मीकीयरामायणम् श्रीमद्वाल्मीकीयरामायणम् बालकाण्डम् प्रथमः सर्गः शतश्लोकीयरामायणम् तपस्वाध्यायनिरतम् तपस्वी वाग्विदां वरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतल्लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधन्नरम् श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकेर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुररिन्दमः
आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः सुललाटः सुविक्रमः समः समविभक्ताङ्गः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो पीनवक्षा विशालाक्षो लक्ष्मीवाञ्छुभलक्षणः लक्ष्मीवाञ्छुभलक्षणः धर्मज्ञः सत्यसन्धश्च धर्मघ्नः सत्यसन्धश्च प्रजानाञ्च हिते रतः प्रजानाञ्च हिते रतः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् प्रजापतिसमश्रीमान् धातारिपुनिषूदनः धातारिपुनिषूदनः रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः सदैव प्रियदर्शनः स च सर्वगुणोपेतः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः क्षमया पृथिवी समः धनदेन समस्त्यागे धनदेन समस्त्यागे सत्ये धर्म इवापरः सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं तमेवं गुणसम्पन्नं रामो सत्यपराक्रमम् रामं सत्यपराक्रमं ज्येष्ठं ज्येष्ठगुणैर्युक्तं ज्येष्ठं ज्येष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः
ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकेयी दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी पूर्वं दत्तवरा देवी वरमेन मयाचता वरमेन मयाचता विवासनं च रामस्य विवासनं च रामस्य भरतस्याभिषेचनं ससत्यवचनाद्राजा ससत्यवचनाद्राजा धर्मपाशेन संयतः धर्मपाशेन संयतः विवासयामास सुतं विवासयामास सुतं रामं दशरथः प्रियं रामं दशरथः प्रियं स जगामवनं वीरः स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहुदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणा वनेत्रयः देवगन्धर्वसङ्काशाः
देवगन्धर्वसङ्काशाः तत्र ते न्यवसन् सुखम् तत्र ते न्यवसन् सुखम् चित्रकूटं गते रामे चित्रकूटं गते रामे पुत्रशोकातुरस्तदा पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गम् राजा दशरथः स्वर्गं जगाम विलपन् सुतम् जगाम विलपन् सुतम् गते तु तस्मिन् भरतो गते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः नैच्छद्राज्यं महाबलः स जगाम वनं वीरो स जगाम वनं वीरो रामपादप्रसादकः रामपादप्रसादकः गत्वा तु स महात्मानं गत्वा तु स महात्मानं रामं सत्यपराक्रमम् रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् इति रामं वचोब्रवीत् रामोऽपि परमोदारः रामोऽपि परमोदारः सुमुखः सुमहायशाः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशात् न चैच्छत्पितुरादेशाद् राज्यं रामो महाबलः राज्यं रामो महाबलः पादुके चास्य राज्याय पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो निवर्तयामास ततो भरतं भरताग्रजः भरतं भरताग्रजः सकाममनवाप्यैव सकाममनवाप्यैव रामपादावुपस्पृशन् रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यम् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया रामागमनकाङ्क्षया गते तु भरते श्रीमान् गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य रामस्तु पुनरालक्ष्य नागरस्य जनस्य च नागरस्य जनस्य च तत्रागमनमेकाग्रो तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् प्रविश्यतु महारण्यम् रामो राजीवलोचनः रामो राजीवलोचनः विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा शरभङ्गं ददर्शः शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् जग्राहैन्द्रं शरासनं खड्गं च परमप्रीतः खड्गं च परमः प्रीतः तूर्णी चाक्षयसायकौ
तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वसतस्तस्य रामस्य वने वनचरैः सह वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् वधायासुररक्षसां स तेषां प्रतिशुश्राव स तेषां प्रतिशुश्राव राक्षसानां तदा वने राक्षसानां तदा वने प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् वधः संयति रक्षसां ऋषीणामग्निकल्पानां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां दण्डकारण्यवासिनां तेन तत्रैव वसता तेन तत्रैव वसता जनस्थाननिवासिनी जनस्थाननिवासिनी विरोपिता शूर्पणखा विरूपिता शूर्पणखा राक्षसी कामरूपिणी राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् ततः शूर्पणखावाक्याद् उद्युक्तान् सर्वराक्षसान् उद्युक्तान् सर्वराक्षसान् खरन्त्रिशिरसं चैव खरन्त्रिशिरसं चैव दूषणं चैव राक्षसम् दूषणं चैव राक्षसं निजघानरणे रामः निजघान रणे रामः तेषां चैव पदानुगान् तेषां चैव पदानुगान् वने तस्मिन् निवसता वने तस्मिन् निवसता जनस्थाननिवासिनां जनस्थाननिवासिनां रक्षसान् निहतान्यासन् रक्षसान्निहतान्यासन् सहस्राणि चतुर्दश सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्च्छितः रावणः क्रोधमूर्च्छितः सहायं वरयामास सहायं वरयामास मारीचन्नाम राक्षसम् मारीचं नाम राक्षसं वार्यमाणः सुबहुशो वार्यमाणः सुबहुशो मारीचेन स रावणः मारीचेन स रावणः न विरोधो बलवता न विरोधो बलवता क्षमो रावणतेन ते क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यम् अनादृत्य तु तद्वाक्यं रावणः कालचोदितः रावणः कालचोदितः जगामसः मारीचः जगामसः मारीचः तस्याश्रमपदं तदा तस्याश्रमपदं तदा तेन मायाविना दूरम् तेन मायाविना दूरम् अपवाह्य नृपात्मजौ अपवाह्य नृपात्मजौ जहार भार्यां रामस्य जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो राघवः शोकसन्तप्तो
समस्तो विललापाकुलेन्द्रियः विललापाकुलेन्द्रियः ततस्तेनैव शोकेन ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् गृध्रं दग्ध्वा जटायुषं मार्गमाणो वने सीताम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः राक्षसं सन्ददर्शः कबन्धन्नामरूपेण कबन्धं नाम रूपेण विकृतं घोरदर्शनम् विकृतं घोरदर्शनं तन्निहत्य महाबाहुः तन्निहत्य महाबाहुः ददाह स्वर्गतश्च सः ददाह स्वर्गतश्च सः स चास्य कथयामास स चास्य कथयामास शबरीं धर्मचारिणीं शबरीं धर्मचारिणीं श्रमणान् धर्मनिपुणाम् श्रमणां धर्मनिपुणाम् अभिगच्छेति राघव अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजाः सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यग् शबर्या पूजितः सम्यग् रामो दशरथात्मजः रामो दशरथात्मजः पम्पातीरे हनुमता पम्पातीरे हनुमता सङ्गतो वानरेणः सङ्गतो वानरेणः हनुमद्वचनाच्चैव हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं सुग्रीवाय च तत्सर्वं संसद्रामो महाबलः शंसद्रामो महाबलः आदितस्तद्यथावृत्तम् आदितस्तद्यथावृत्तं सीतायाश्च विशेषतः सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः श्रुत्वा रामस्य वानरः चकार सख्यं रामेण चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम् प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन ततो वानरराजेन वैरानुकथनं प्रति रामायावेदितं सर्वं रामायावेदितं सर्वं प्रणयाद्दुःखितेन च प्रणयाद्दुःखितेन च प्रतिज्ञातं च रामेण प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चिक्षेप
पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं सम्पूर्णं दशयोजनं बिभेद च पुनस्तालान् बिभेद च पुनस्तालान् सप्तैकेन महेषुणा सप्तैकेन महेषुणा गिरिं रसातलं चैव गिरिं रसातलं चैव जनयन् प्रत्ययं तदा जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः विश्वस्तः स महाकपिः किष्किन्धां रामसहितो किष्किन्धां रामसहितो जगाम च गुहां तदा जगाम च गुहान् तदा ततो गर्जद्धरिवरः ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः सुग्रीवो हेमपिङ्गळः तेन नादेन महता तेन नादेन महता निर्जगाम हरीश्वरः निर्जगाम हरीश्वरः अनुमान्य तदा ताराम् अनुमान्य तदा ताराम् सुग्रीवेण समागतः सुग्रीवेण समागतः निजघान च तत्रैनं निजघाण च तत्रैनं शरेणैकेन राघवः शरैणैकेन राघवः ततः सुग्रीववचनात् ततः सुग्रीववचनात् हत्वा वालिनमाहवे हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् राघवः प्रत्यपादयत् स च सर्वान् समानीय स च सर्वान् समानीय वानरान् वानरर्षभः वानरान् वानरर्षभः दिशः प्रस्थापयामास दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजाम् दिदृक्षुर्जनकात्मजाम् ततो गृध्रस्य वचनात् ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली सम्पातैर्हनुमान् बली शतयोजनविस्तीर्णम् शतयोजनविस्तीर्णम् पुप्लुवे लवणार्णवम् पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य तत्र लङ्कां समासाद्य पुरीं रावणपालिताम् पुरीं रावणपालिताम् ददर्श सीतां ध्यायन्तीम् ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् अशोकवनिकां गताम् निवेदयित्वाभिज्ञानम् निवेदयित्वाभिज्ञानम् प्रवृत्तिं विनिवेद्य च प्रवृत्तिं विनिवेद्य च समाश्वास्य च वैदेहीम् समाश्वास्य च वैदेहीं मर्दयामास तोरणम् मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिष्य शूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानम् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहाद्वरात् ज्ञात्वा पैतामहाद्वरात् मर्षयन् राक्षसान् वीरो मर्षयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया
यन्त्रिणस्तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्काम् ततो दग्ध्वा पुरील्लङ्काम् ऋते सीतां च मैथिलीम् ऋते सीतां च मैथिलीम् रामाय प्रियमाख्यातुम् रामाय प्रियमाख्यातुम् पुनरायान्महाकपिः पुनरायान्महाकपिः सोऽभिगम्य महात्मानम् सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणम् कृत्वा रामं प्रदक्षिणम् न्यवेदयदमेयात्मा न्यवेदयदमेयात्मा दृष्टासीतेति तत्त्वतः दृष्टासीतेति तत्त्वतः ततः सुग्रीवसहितो ततः सुग्रीवसहितो गत्वा तीरं महोदधेः गत्वा तीरं महोदधेः समुद्रं क्षोभयामास समुद्रं क्षोभयामास शरैरादित्यसन्निभैः शरैरादित्यसन्निभैः दर्शयामास चात्मानं दर्शयामास चात्मानं समुद्रः सरितां पतिः समुद्रः सरितां पतिः समुद्रवचनाच्चैव समुद्रवचनाच्चैव नलं सेतुमकारयत् नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्काम् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे हत्वा रावणमाहवे रामः सीतामनुप्राप्य रामः सीतामनुप्राप्य परां व्रीडामुपागमत् परां व्रीडामुपागमत् तामुवाच ततो रामः तामुवाच ततो रामः परुषं जनसंसदि परुषं जनसंसदि अमृष्यमाणा सा सीता अमृष्यमाणा सा सीता विवेशज्वलनं सति विवेशज्वलनं सति ततोऽग्निवचनात् सीताम् ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् ज्ञात्वा विगतकल्मषां कर्मणा तेन महता कर्मणा तेन महता त्रैलोक्यं सचराचरम् त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टम् सदेवर्षिगणं तुष्टं राघवस्य महात्मनः राघवस्य महात्मनः बभौ रामः सम्प्रहृष्टः बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः पूजितः सर्वदैवतैः अभिषिच्य च लङ्कायाम् अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः पुष्पकेण सुहृद्वृतः भरद्वाजाश्रमं गत्वा भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः रामः सत्यपराक्रमः भरतस्यान्तिके रामो भरतस्यान्तिके रामो हनूमन्तं व्यसर्जयत् हनूमन्तं व्यसर्जयत् पुनराख्यायिकाञ्जल्पन् पुनराख्यायिकाञ्जल्पन् सुग्रीवसहितस्तदा सुग्रीवसहितस्तदा
तदा पुष्पकं तत्समारुह्य पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामै ययौ तदा नन्दिग्रामे जटां हित्वा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नघः भ्रातृभिः सहितो नघः रामः सीतामनुप्राप्य रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् राज्यं पुनरवाप्तवान् प्रहृष्टमुदितो लोकः प्रहृष्टमुदितो लोकः तुष्टः पुष्टः सुधार्मिकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः दुर्भिक्षभयवर्जितः न पुत्रमरणं केचित् न पुत्रमरणं केचित् द्रक्ष्यन्ति पुरुषाः क्वचित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यम् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रताः भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः नाप्सु मज्जन्ति जन्तवः न वातजं भयं किञ्चित् न वातजं भयं किञ्चित् नापि ज्वरकृतं तथा नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न चापि क्षुद्भयं तत्र न तस्करभयं तथा न तस्करभयं तथा नगराणि च राष्ट्राणि नगराणि च राष्ट्राणि धनधान्ययुतानि च धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः तथा बहुसुवर्णकैः गवाङ्कोट्ययुतं दत्त्वा गवां कोट्ययुतं दत्त्वा विद्वद्भ्यो विधिपूर्वकम् विद्वद्भ्यो विधिपूर्वकम् असङ्ख्येयं धनं दत्त्वा असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः ब्राह्मणेभ्यो महायशाः राजवंशाञ्छतगुणान् राजवंशाञ्छतगुणान् स्थापयिष्यति राघवः स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षसहस्राणि दशवर्षशतानि च दशवर्षशतानि च रामो राज्यमुपासित्वा रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नम् इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितम् पुण्यं वेदैश्च संहितं यः पठेद्रामचरितम् यः पठेद्रामचरितं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् एतदाख्यानमायुष्यं पठन् रामायणं नरः पठन् रामायणं नरः सपुत्रपौत्रः सगणः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात्
पठन् द्विजो वागृषभत्वमीयात् स्यात्क्षत्रियो भूमिपतित्वमीयात् स्यात्क्षत्रियो भूमिपतित्वमीयात् वणिग्जनः पण्यफलत्वमीयात् वणिग्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे बालकाण्डे प्रथमः सर्गः प्रथमः सर्गः।